वर्तमानानि वेदेन्नमृतं मध्यञ्जायरञ्जयेन वेदार्थेन देवो याति पुनानपश्यन् स्वाहा सूर्यग्रहाय इदन्न मम अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतस्वाहा अग्नये इदन्न मम तद्रुद्राय पदेशमेदष्टमाय तव्यते होदेव सन्तमकं हृदये स्वाहा रुद्राय इदन्न मम अधिदेवता प्रत्यधिदेवता सहित सूर्यग्रहाय स्वाहा सूर्यग्रहदेवताय इदन्न मम तर्वात् आप्याय स्वतमेतते स्वतस्वामवृष्टियं भव पादसदङ्गदे स्वाहा चन्द्रग्रहाय इदन्न मम अप्सुमे सोम अपरवेदन्तर्विश्वानिवेशज अग्निं च विश्वशम्भो मावच्च विश्ववेशजे स्वाहा आपः इदन्न मम गौरीमिमायषदिदाने दक्षद्येकपदेर्विपदेतादिष्पदे अष्टापदेर्नवपदे वपोपुषे सहस्राक्षरा परमे तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां विदुरे भवनादिनां निलये सर्वविद्यानां दर्शनामूर्तये नमः दिव्या ओं नेत्रादिव्या ओं केशवाय स्वाहा युवकल्पमनिलदति ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं विक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः जयराय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं वेंकटरमणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अदोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तो भवतविजाताः एते बुम्भरकाः एतेषां विरोधेन ब्रह्मकर्म समारभेतो देवी गायत्र्येणस्तुच्छन्दप्राणायामे विनियोगः ॐ भूः भुवः वं शुभः ॐ महः ॐ जनः ॐ तपः ॐ दध्यं दच्छवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ममापोज्योतिरसोऽमृतं ब्रह्मापोर्भवश्वर ॐ ममानुकोटि हृदयं मेदचैवेचकोनि मम उपार्थ समस्त त्रिदक्षयद्वारा परमेश्वरमध्यस्य परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्राह्मणः द्वितीयपरार्धश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे रम्भोद्वीपे भरतवर्षे भरतगन्धे मेरोः दक्षिणे दिग्भागे त्रिशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योः मध्यप्रदेशे सीतारामाञ्जनेयस्वामी देवदासनिलवस्मिन् वर्तमानवाहारगिरान्द्रमाणेन शोभाकृतनाम संवत्सरे उत्तरायणे हेमन्तऋतौ पुष्यमासे बहुलपक्षे चतुर्दश्यां वासरस्तु भाद्रपनक्षत्रे उपयोगे उपकरणे एवं गण विशेषण विशिष्टायां सुपतितौ श्रीमां त्रिमतः मतिर्मानस्य गोत्रः गोत्रोद्भवस्य काश्यपसगोत्रोद्भवस्य सुप्रसाद नामधेयस्य धर्मपत्नीतमेतस्य मल्लेश्वरी नामदेवते सह कुटुम्बस्य गणेश नामधेयस्य नलिनी नामदेवते सह कुटुम्बस्य अनुराधा नक्षत्रजातस्य कौण्डिन्यसगोत्रोद्भवस्य लक्ष्मी नरसिंहराव नामधेयस्य पुण्यलक्ष्मी नामधेयस्य सिंधुश्री नामधेयस्य संदीप नामधेयस्य उषा नामधेयस्य अनीश नामधेयस्य सह कुटुम्बस्य अशर्मानस्य गोत्रः गोत्रोद्भवस्य देवगतिगोत्रोद्भवस्य बाबूराव नामधेयस्य धर्मपत्नीः शोभा नामदेवते सह कुटुम्बस्य शर्मानस्य रामदास नामधेयस्य कुन्तला नामधेयस्य कृष्णा नामधेयस्य ज्ञानेश्वर नामधेयस्य अस्माकं सह कुटुम्बस्य हरिदशगोत्रोद्भवस्य वीरभद्रराव नामधेयस्य अनुराधा नक्षत्रजातस्य काश्यपसगोत्रोद्भवस्य वेङ्कटमोहन नामधेयस्य साई वीरलक्ष्मी नामधेयस्य वेङ्कटगङ्गाधरमणोज नामधेयस्य पाण्डुरङ्गनिखिल नामधेयस्य रघुकुलगोत्रोद्भवस्य कृष्णम् अस्माकं सह कुटुम्बानाम् भारद्वाजगोत्रोद्भवस्य भरद्वाज नामधेयस्य
वसिष्ठानामधेयस्य कौञ्जन्य कौशिकसगोत्रोद्भवस्य श्रीनिवासनामधेयस्य सुमानामदेवतेरः कुटुम्बस्य कौशिकनामधेयस्य चित्तानक्षत्रजातस्य कौञ्जन्यगोत्रोद्भवस्य नागपुरी रवीन्द्रकुमारनामधेयस्य चित्तानक्षत्रजातस्य नागमणिनामधेयस्य अश्विनी नक्षत्रजातस्य वीरलक्ष्मीनामधेयस्य साधनानामधेयस्य चित्तानक्षत्रजातस्य साकेतकुमारनामधेयस्य विशाखानक्षत्रजातस्य सह कुटुम्बस्य दन्तालगोत्रोद्भवस्य नागेश्वरनामधेयस्य ललितानामधेयस्य वृतिक्यशस्वीनामधेयस्य दोरन्नामधेयस्य वेङ्कटसायिनामधेयस्य कुटुम्बस्य कौञ्जन्यगोत्रोद्भवस्य गवास्करनामधेयस्य कल्पनानामधेयस्य सहस्रानामधेयस्य यश्विन् गौडनामधेयस्य सत्यम्मनामधेयस्य उत्पल्लगोत्रोद्भवस्य दुर्गं श्रीनिवासरावनामधेयस्य लतानामधेयस्य दीक्षितानामधेयस्य जान्वितानामधेयस्य गैचर्लगोत्रोद्भवस्य महेन्द्रनामधेयस्य मध्ये रमानामधेयस्य राजशेखररेड्डिनामधेयस्य त्रीजानामधेयस्य पालितगोत्रोद्भवस्य तिरुमलरावनामधेयस्य राधामनोहरीनामधेयस्य रामप्रसादनामधेयस्य ललितानामधेयस्य नवीन कुमारनामधेयस्य श्रीवाणीनामधेयस्य साई श्रुतिनामधेयस्य साई कृतिनामधेयस्य कुटुम्बस्य चण्डीगोत्रोद्भवस्य हरिकृष्णानामधेयस्य सुमलतानामधेयस्य रामकृष्णानामधेयस्य जानकीनामधेयस्य कुटुम्बस्य नमः आनर्हतेभ्यो देवानागपतेभ्यो स्वाहा ओम द्रावे अन्धसस्पदे दरिद्रं नीललोहिताय येषां पुरुषाणामेषा असोनां मा भैर्मा रोम येषां किञ्चनाममत स्वाहा रुद्रायदन्न मम याते रुद्रशिवा तनो शिवा विस्वाह भेषजे शिवा रुद्रस्य भेषजे दयानो मृतजीवसे स्वाहा इमाकं रुद्राय तपसे कपर्धिने क्षयद्वैराय प्रवरामहे मतं मदानसमसद्विपजेति दुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरं स्वाहा मृडानारुद्रोदनामयक्षदिक्षयद्वैराय नमता विदेमदेच्छञ्जोच्च मनोराय देविता तदस्यामदौ रुद्रप्रणीतौ स्वाहा रुद्राय तन्नमः मानो महान्तमतमानार्पकं मानवक्षन्तमतमानवक्षतं मानावतिः पितरं मोतमातरं प्रियामानुर्तन्वो रुद्ररीरिष स्वाहा मानस्तोकेतनय मान आयुष्यमान घोषमान अश्वेशरीरिषः वीरान् मानो रुद्रभामिर् वदेरविष्मन्दानवरा विदेमते स्वाहा मारात्रगोक्तवदपोरशक्नयद्वैराय सुमन्नस्पेद अस्तो रक्षा जनो अधिचदेव ब्रूह्यदा जनधर्मयच्छति परगा स्वाहा सुहृत्प्रदङ्गत्तसदं यवान भृगन्न भीम वहत्नमुग्रं मृदा चरित्र रुद्रस्तवान अन्यन्ते अस्मन्निवपन्तसेन स्वाहा भरेनो रुद्रस्य हेतुरनुक्तवरिद्वेषस्य धर्मदिरगायोः अवस्थिरामकभद्भ्यतनुत्वमेदवस्तोकाय तनयाय प्रलया स्वाहा मेढुष्टमशिवतमशिव न सुमना भवामरमे वृक्ष आयुधं निधाय कृत्यं वसान आचरपिनाकं विप्रदागहि स्वाहा विकिरदविदायित नमस्ते अस्तु भगवः यास्ते सहस्रगं योतयोन्यमस्पन्निवपन्तदा स्वाहा सहस्राणि सहस्रदा बाहोस्तव एतयः दातामीशान भगवत्पराजेन मुखाकृति स्वाहा सहस्राणि सहस्रशोय रुद्रा अधिभूम्यां देशागं सहस्रयोजनेव तन्वानि तन्मते स्वाहा अस्मिन् महत्यर्नवे अन्तरिक्षे भवा अधि तेषागं भ्रात्रयोजनेव धन्वानि तन्मते स्वाहा नीलग्रीवांसि दिगन्ता सर्वा अतः क्षमाचराः तेषागं भ्रात्रयोजनेव धन्वानि तन्मते स्वाहा नीलग्रीवासि दिगन्ता दिपगं रुद्रा उपस्थिताः तेषागं भ्रात्रयोजनेव धन्वानि तन्मते स्वाहा रुद्राय तन्नमः ये वृक्षेषु सत्पिञ्जरा नीलग्रीव विनायितः तेषागं भ्रात्रयोजनेव धन्वानि तन्मते स्वाहा रुद्राय तन्नो ये भूतानामधिपतयो विशिखासकवर्धिनः
तेषागं धात्रयोजनेव तन्वानि तन्मसे स्वाहा रुद्रायतन्नमा ए अन्येषु विविध्यन्ति वार्तेषु पिबतो जनानो तेषागं धात्रयोजनेव तन्वानि तन्मसे स्वाहा ये पदां परिरक्षय ऐलप्रदाय व्युतः तेषागं धात्रयोजनेव तन्वानि तन्मसे स्वाहा रुद्रायतन्नमा एतावंसस्य भूयागंसस्य दिशो रुद्राविदस्तिरे तेषागं धात्रयोजनेव तन्वानि तन्मते स्वाहा रुद्रायतन्नमा नमो रुद्रेभ्यो ये पृथिव्यां येषामन्नं विषवस वस्तेभ्यो दश प्राचेर्द दश दक्षिणा दश प्रचेते दशोदीचे दशोद्वस्तेभ्यो नमस्ते नामदेन्द्रयन्तिष्मायच्युतम्बो जम्भे ददामि स्वाहा रुद्रायतन्नमा नमो रुद्रेभ्यो ये अन्तरिक्षे येषां वात इषवस्तेभ्यो दश प्राचेर्द दश दक्षिणा दश प्रचेते दशोदीचे दशोद्वस्तेभ्यो नमस्ते नामदेन्द्रयन्तिष्मायच्युतम्बो जम्भे ददामि स्वाहा रुद्रायतन्नमा नमो रुद्रेभ्यो ये दिव्येषां वर्षमिषवस्तेभ्यो दश प्राचेर्भ्य दश दक्षिणा दश प्रचेते दशोदीचे दशोद्वस्तेभ्यो नमस्ते नवरेन्द्रयन्तिष्मायच्युतम्बो तम्बो जम्भे ददामि स्वाहा रुद्रायतन्नमा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनान् मृत्योर्क्षेममृता स्वाहा मृत्युञ्जयायतन्नमा तो रुद्रोऽग्नात्रयोषधीशयो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु स्वाहा रुद्रायतन्नमा या ते रुद्रपुरोधदन्तध्वानध्वाद तस्मै नवत्सरेण नमस्करोमि स्वाहा रुद्रायतन्नमा या ते रुद्रदक्षिणा नवत्वधाद अनुवत्सरेण स्वरिवत्सरेण नमस्करोमि स्वाहा रुद्रायतन्नमा सञ्च मे मयच्च मे न कामच्च मे कामच्च मे भगच्च मे द्रविणञ्च मे विघ्नेन कल्पतागं स्वाहा रुद्रायतन्नमा यन्ता च मे दत्ता च मे क्षेमच्च मे धृतिच्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे श्रीरञ्च मे लयच्च मे विघ्नेन कल्पतागं स्वाहा रुद्रायतन्नमा वृतञ्च मे अमृतञ्च मे क्ष्मञ्च मे नामयच्च मे जीवादुच्च मे दीर्घायित्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे शूचा च मे सुजनञ्च मे विघ्नेन कल्पतागं स्वाहा रुद्रायैदन्नमा इति रुद्रहोमं समर्पयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा महागणपतये नमः तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् स्वाहा सुब्रह्मण्येश्वराय नमः भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्त्रः प्रचोदयात् स्वाहा श्रीधर्मशास्त्राय नमः ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा दुर्गायै नमः ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महालक्ष्म्यै नमः ओम आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् स्वाहा नमः ओम दशरथात्मजाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् स्वाहा रामचन्द्राय नमः ओम रायनाथाय विद्महे श्रीनिवासाय धीमहि तन्नो रायनाथः प्रचोदयात् स्वाहा रायनाथाय नमः ओम गुरुदेवाय विद्महे परब्रह्मणे धीमहि तन्नो गुरुः प्रचोदयात् स्वाहा
गुरुदेवाय इदं नमः। ॐ जलबिम्बाय विद्महे नीलपुरुषाय धीमहि तन्नो समुद्र प्रचोदयात् स्वाहा। जलबिम्बाय इदं नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। विष्णवे इदं नमः। ॐ वेङ्कटेशाय विद्महे श्रीमन्नाथाय धीमहि तन्नो श्रीनिवास प्रचोदयात् स्वाहा। श्रीनिवासाय इदं नमः। ॐ वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंह प्रचोदयात् स्वाहा। नारसिंहाय इदं नमः। ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा। हंसाय इदं नमः। ॐ सकल मंत्रतंत्र लोभ प्रायश्चित्तार्थं 10 गायत्री मूलमन्त्रं करिष्ये। स्वाहा। गायत्री इदं नमः। ओम भूर्भुवः स्वः स्वाहा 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 स्वाहा। गायत्री नमः। स्वाहा गायत्री नमः। स्वाहा गायत्री नमः। स्वाहा गायत्री नमः। स्वाहा गायत्री नमः। महासरस्वत्यै स्वाहा। सरस्वत्यै नमः। ॐ सकल देवताभ्यो नमः। गोपालाय विद्महे गोपी जलवल्लभाय धीमहि तन्नो गोपाल प्रचोदयात् स्वाहा। गोपालाय नमः। ओम भू स्वाहा। ओम भव स्वाहा। ओम शुभ स्वाहा। ओम भूर्भुव स्वाहा। प्रजापतये नमः। कोपरकाय देशे ఇక్కడే కొట్టేది 12 నిమిషాలు వచ్చింది సార్. బాగా వచ్చింది కదా. నిన్న అక్కడి నుంచి వస్తే షాడో వచ్చింది, ఈ కూడా దాంట్లో మొత్తం ట్రాఫిక్ అంతా వచ్చింది. ఈ రోజు బాగా వచ్చింది, ఏదున్నా ఈ అట్మాస్ఫియర్ వచ్చింది బాగా. వైట్ కూడా వచ్చింది. నిన్న మొత్తం చీకటి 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 వచ్చింది. ఇటు సూర్యుడు వెళ్తారు వాళ్ళు కదా. ఇవాళ నైవేద్యం పెట్టి ఆరతి అండి వీరభద్రరావు గారు. ఓం భూర్భువః స్వాహా తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో ఓం విఘ్నేశ్వర దేవతాభ్యో నమః. ఆదిత్యాది నవగ్రహ దేవత లక్ష్మీ గణపతి దేవత రుద్రదేవత సకల దేవతాభ్యో నమః. నారికేల అవతర నైవేదనం సమర్పయామి. ఓం ప్రాణాయ స్వాహా. బ్రహ్మణే స్వాహ. మధ్య వర్ధయమానం దాజవర్ణయం సమర్పయామి. ఆరతి 2 కర్పూర బిళ్ళలు వేసుకోండి. డబ్బా అక్కడే ఉంది. అగ్గిపెట్టా
భారతి ఓం హిరణ్యపాత్రం మదవాపర్ణం దదాదే రవియోగానే హోమగుండానికి కళ్ళగద్ద వేసి అక్కడ పెట్టేసి అందరికి చూపించండి. రక్షాం ధారయామి నమస్కారం కళ్ళగద్దుకోండి. జై బల యజ్ఞేశ్వర భగవాన్ కి జై. జై బల యజ్ఞేశ్వర భగవాన్ కి జై. యజ్ఞేశ్వర దేవతానుగ్రహ ప్రసాద సిద్ధిరస్తు. ఇలా చేయలేదు.